ब्राह्मण प्रार्थना पावनः सर्ववर्णानां ब्रह्मणा ब्रह्मरूपिणः अनुगृह्णन्तु मामद्य ग्रहशान्ताय कर्मणि स्वस्वकर्म रता नित्यं वेदशास्त्रार्थकोविदः श्रोत्रियः सत्यवाचश्च ग्रहध्यान रतः सदा यद्वाक्यामृतसंसिक्ता वृद्धियन्ति नरद्रुमः अङ्गीकुर्वन् तु मत्कर्म कल्पद्रुम समाशिषः यथोक्त नियमैर्युक्ता मंत्रार्थे स्थिरबुद्धयः यत्कपालोकनात् सर्वा हृदयो वृद्धिमाप्नुयुः आयुरारोग्य पुत्रादि सुखं श्री प्राप्तये मम आपद्विघ्न विनाशाय शत्रुबुद्धिक्षयाय च आदित्या ग्रहाः सर्वे राहुकेतु पुरः सराः ग्रहदेवादिदेवैश्च नक्षत्राणां च देवतेः इंद्रादिभिः च दिक्पालैर्ब्रह्मा विष्णु महेश्वरः वास्तुदुर्गा गणेशैश्च क्षेत्रपाले न संयुक्तैः भौमान्तरिक्ष देवैश्च कुलदेव्या च मातृभिः चतुर्भिश्च वेदैश्च रुद्रेण सहितास्तथा स्वागतं बोध विजयश्रेष्ठा मदनुग्रहकारकाः अयमर्घ्य इदं पाद्यं भवद्भिः प्रतिगृह्यतां चरणाक्षा लनोदेवास तुष्यन्ति शुद्धमानसाः तज्जले न च संसिक्ताः पूर्णकामाः भवन्तु मे इमं वो अर्घ्यं प्रयच्छामि गृह्णन्तु प्रीतमानसाः पावयन्तु च मां नित्यं पूरयन्तु मनोरथान् अर्घ्यः प्रतिगृह्यतां प्रतिगृह्णामि।